इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः दिव्यानन्दझाः आदौ मुख्यवार्ताः प्रधानमन्त्री नरेन्द्रमोदी भारतस्य कृषकाणां यूनाम् उद्योगिनां च जीवनपरिवर्तनाय प्राविधिकी प्रयोगलाभविषये गूगल समवायस्य मुख्यकार्यकार्यधिकारिणा सुन्दरपिचायिना समं समभाषत। अत्रावसरे आन्तर्जालिक सामग्री सुरक्षादि विषयम् अभिलक्ष्य अपि चर्चा जाता। गूगल समवायेन भारतीयान्तर्जालिकार्थ व्यवस्थां प्रोत्साहयितुं देशे 75,000 कोटि रूप्यकात्मक निवेशाय समुद्घोषितम्। भारत चीनयोः कोर कमाण्डर स्तरीयं सैन्य सम्भाषणम् अद्य पूर्वीय लद्दाखे चुशूले भविष्यति। अपि च देशे कोविड ऊनविंशति संक्रमणात् मुक्तिम् आप्तवतां जनानां प्रतिशतता एधित्वा 63.01% संवृत्तास्ति। वार्ताः विशदीकृत्य प्रधानमन्त्री नरेन्द्रमोदी न्यगादीत् यत् भारतीयानां प्राविधिक्या समं सामञ्जस्यं जवीयस्यागत्या जायते। दृश्य श्रव्य तन्त्र माध्यमेन ह्यः प्रधानमन्त्री भारतस्य कृषकाणां यूनाम् उद्योगिनां च जीवन परिवर्तनाय प्राविधिकी प्रयोग लाभ विषये गूगल समवायस्य मुख्य कार्यकार्यधिकारिणा सुन्दर पिचायिना समं समभाषत। अत्रावसरे आन्तर्जालिक सामग्री सुरक्षादि विषयम् अभिलक्ष्य अपि चर्चा जाता। श्रीमता मोदिना उक्तं यत् भारतीयार्थव्यवस्था विश्वस्य सर्वाधिक मुक्तार्थव्यवस्थास् अन्यतमा विद्यते। तेन तादृशानाम् आन्तर्जालिक प्रयोगशालानां निर्माणाय बलं प्रदत्तं यैः न केवलं छात्राः अपितु कृषकाः अपि लाभान्विताः भवेयुः। श्री पिचाई अपि चर्चावसरे नूतनानां गूगल उत्पादानां भारते गूगल विहित प्रयासानां विषये सविस्तरं व्यज्ञापयत्। गूगल समवायेन भारतीयान्तर्जालिकार्थ व्यवस्थां प्रोत्साहयितुं देशे 75,000 कोटि रूप्यकात्मक निवेशाय समुद्घोषितम्। गूगल फॉर इंडिया कार्यक्रमावसरे गूगल समवायस्य मुख्य कार्यकार्यधिकारिणा सुन्दर पिचाईना गतवासरे एतद्विषयिणी घोषणा कृता। तेनोक्तं यत् पदक्षेपोऽयं भारतस्य अन्तर्जालीयार्थव्यवस्था भविष्ययोः अस्मदीय समवायस्य विश्वासस्य प्रतीकत्वेन वर्तते। श्री पिचाई व्यज्ञापयत् यत् निवेशोऽयं मुख्यरूपेण भारतस्य प्रमुखेष् चतुर्ष् अंकीकरण क्षेत्रेष् भविष्यति। भारत चीनयोः कोर कमाण्डर स्तरीयं सैन्य सम्भाषणम् अद्य पूर्वीय लद्दाखे चुशूले भविष्यति। शासकीय स्रोतसां सन्दर्भानुसारि अस्मदीयेन वार्ताहरेण विज्ञापितं यद् उपवेशनावधौ मुख्यरूपेण वास्तविक नियन्त्रण रेखास्थितिं सामान्यीकर्तुं द्वितीयवारं परिचर्चिष्यते। ध्यातव्यमस्ति यत् चीनेन नैकेभ्यः सीमाक्षेत्रेभ्यः स्वसैन्यबलानि अपाकृतानि। स्थलसेनाध्यक्षः जनरल मनोज मुकुन्द नरवणे गतवासरे जम्मू पठानकोट क्षेत्रे पुरोवर्ति क्षेत्रेष् निरीक्षणं विधाय वर्तमान सुरक्षा स्थितिं सन्नद्ध सैन्य परिचालन व्यवस्थां च समीक्षत। यात्रावसरे असौ सैन्याधिकारिभिः सैनिकैश्च समं अभाषत। पाकिस्तानेन संघर्ष विरामोल्लंघनस्य आततायिनाम् अवैध प्रवेशस्य च प्रयासान् दृढतया विफलीकर्तुं तेन बलं प्रदत्तम्। देशे 5,00,000 जनाः कोरोना संक्रमणात् विमुक्ताः। अधुनावधि देशे कोविड ऊनविंशति संक्रमणात् मुक्तिमाप्तवतां जनानां प्रतिशतता एधित्वा 63.01% संवृत्तास्ति। स्वास्थ्य परिवार कल्याण मन्त्रालयस्य एकेन अधिकारिणा गतवासरे विज्ञापितं यद् विगते अहोरात्रे आहत्य 63,09,000 द्विलक्ष संख्याकानि परीक्षणानि जातानि इति वार्ताः।